ओम श्री गुरुभ्यो नमः हरि ओम आगमार्थं तु देवानां रक्षतां उरुघण्टारवन्नित्यं देवताह्वानलाञ्छनम् एष रक्षो हर श्रीबान्धर्वासरविनाशनः अनेन घण्टामभ्यर्थवादयेत्तां मनोहरं देहो देवालयः प्रोक्तो जीवो देवस्याशिवः यजेरज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् उत्तप्तोज्ज्वलकाञ्चनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकवृत्तिका विलसति स्तम्भैश्च हिमेष्वैः द्वारीश्चामररत्तराजक्षिते शोभामहीमण्डिरेः तत्रान्यैरपि चित्रशङ्खधवली प्रोद्भासते स्वस्तिकैः मुक्ताजालविलम्ब्रमण्डपयुधैश्च सोपानकैः नानारत्नविन्वितैश्च कलशीरत्यन्तशोभावकं माणिक्योज्ज्वलदीपदीप्तिरचिते लक्ष्मी विलासात्मनं ध्यायेर्मण्डपमर्तनेषु कलशे एवविधं साधकः मण्डपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओं पूर्वद्वारे द्वारश्रीर्मः धात्रैर्मः विधात्रैर्मः दक्षिणद्वारे द्वारश्रीर्मः चन्दाय नमः प्रचण्डाय नमः पश्चिमद्वारे द्वारश्रीर्मः जजाय नमः विजयाय नमः उत्तरद्वारे द्वारश्रीर्मः शङ्खनिधये नमः पुष्पनिधये नमः द्वारपालकपूजां समर्पयामि। ओं ह्रीं ब्रह्मात्माद्यशेषगुरुपारम्पर्यक्रमेण स्वगुरुपादाम्बुजं यावत् तावत् प्रणौमि। आसनमन्त्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कूर्मो देवता आधारशक्तिकमलासनाय नमः पृथ्वीत्वया लोका देवित्वं विष्णुनाधृता पञ्चधारयमान् देवी पवित्रं गुरुशासनं कूर्मासनाय नमः। अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन शन्दुषवाच्यला तीक्ष्णतमश्रमहाकाया कल्पान्तधानोपमा भैरवाय नमस्तुभ्यमनुज्ञान् धातुमर्हसि अपक्रामन्तु भूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकं वसुमारभे। ओं शं रं लं यम् अस्त्राय फट्। ओं गुरुभ्यो नमः गङ्गणपतये मातं दुर्गाजीवाक्षं क्षेत्रपालाय नमः सरस्वती मापं परमात्मने नमः। प्रणवस्य परब्रह्म ऋषिः देवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः। ओं भूः ओं भुवः ओं सुवः ओं वः ओं जनः ओं तपः ओं सत्यम्। ओमापो ज्योतिर्होमं ब्रह्मभूद्भवस्वरोम्। ओं नमो नारायणाय गङ्गाद्या सर्वतीर्था सन्निहिता सन्तु श्रीगङ्गे श्रीभागीरथि तच्छंयोरावृणीभय गातुं यज्ञाय गातुं यज्ञपतये स्वस्तिरस्वनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भयशरमहिन्नो सुतरे शञ्चतुष्पदे। ओं शान्ति शान्ति शान्तिः आत्मशरीरशुद्धिरस्तु। कलशार्चनं करिष्ये कलशस्य मुखे विष्णुकण्ठे रुद्रसमाहिताः मूले तत्र स्थितो ब्रह्मा मध्ये मातगणास्ताः कुक्षौ तथा गता सर्वे सप्तद्वीपावसुन्दराः ऋग्वेदोऽथयजुर्वेदसामवेदो ह्यधर्मणः अङ्गैष्टसहिना सर्वे कलशसमाहिताः अत्र गायत्री सावित्री शान्तिपुष्टिकरी तथा आयान्तु पमदेहस्य तुदक्षयकारकाः सर्वे समुद्राश्रितस्तीर्थानि जलदानदाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले सन्निधिं कुरु। कलशदेवताभ्योर्मः ध्यान आवाहनादि षोडशोपचारपूजा समर्पयामि। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे। स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधारं शङ्खनिधाय ॐ ॐ ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नृषी भव ठम्ममृती भव शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्यायुद्महे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात् पाञ्चजन्यायुद्महे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात् पाञ्चजन्यायुद्महे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात्। त्रैलोक्यां यानि तीर्थानि वासुदेवस्यनाज्ञया शङ्खेरिष्ठं राजेन्द्र तस्मात् शङ्खं प्रपूजयेत्। त्वं पुरा सागरोत्पन्नविष्णुना विधृतकरे गर्भादेवारि नारीणां विशीर्यन्ते सहस्रदा तव नाथेन पाताले पाञ्चजन्यनमोऽस्तुते विलय्यान्ति पापानि हिमवद्भास्करो रजे दर्शनादेव शङ्खस्य किं पुरस्प्रथनैरतो नत्वा शङ्खङ्करे कृत्वा मन्त्रैरैवद्वैष्णवी स्नापयति गोविन्दं तस्य पुण्यवरन्तकं शङ्खतीर्थं कलशोदके निक्षिप्य देवस्य मूर्धस्त्रिः प्रोक्ष्या पूजोपकरणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यस्य सन्तोषं भ्रावितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यायुतं दहेत्। आत्मनैर्मः अन्तरात्मनैव परमात्मनैर्मः गन्धपुष्पाक्षतधूपदीपनैवेद्य नमस्कारादि सर्वोपपूजा समर्पयामि। नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं विश्वातीतं त्रिगुणरहितं नमामि। अच्युतोऽहमनन्तोऽहं गोविन्दो हर्षवश्वः देहो देवालयः प्रोक्तो जीवो देवस्ताशिवः त्यजेरज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत्। भो दीपदेवीरूपस्थं कर्मसाख्यैः विघ्नकृत यावत् कर्मसमाप्तिः स्यात् तावत् त्वं सुस्थिरो भव। दीपाधारयन्त्राय नमः महालक्ष्मी नमः। करिष्यमाणकर्मणः निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये। हस्ते दूर्वाक्षतान् गृहीत्वा गणपतिं ध्यायेत्। ओं गणानां त्वा गणपतिं भवामहे कविं कवीनौ उपवश्यवस्त्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा
आनशृण्वन्नोतिभिः ओं भूर्भुवस्वरों श्रीमन्महागणाधीश्वरम् आवाहयामि आवाहित महागणाधीश्वरान् नमस्कृत्य करिष्ये तीव्राजी नमः ज्वालन्नी नमः नन्दाजी नमः भोगदाजी नमः कामरूपिणी नमः उग्राजी नमः तेजोवत्नी नमः सत्याजी नमः विघ्ननाशिनी नमः नमस्कृत्य समर्पयामि ओं नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तवजं शुद्धं त्वामद्य गणराजका अरण्यामिव हव्याशं मूर्त्यामावाहयाम्यहम् ओं भूर्भुवस्वरों सशक्तिसाङ्गसायुध सवाहर सपरिवार सर्वालङ्कारभूषित श्रीमन्महागणाधीश्वरान् भूर्भुवस्वरोम् आवाहयामि आवाहितो भव संस्थापितो भव सन्निहितो भव निरुद्धो भव अवगुण्ठितो भव प्रतीक्षणो भव व्याप्तो भव सुप्रसन्नवरदो भव क्षमस्वासान्निध्यं गुरु ओं एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् इदमर्घ्यमिदमर्घ्यं गणकरशीलदर्गायत्री छन्दः श्रीमहागणाधीश्वरो देवता रक्तोरक्ताङ्गरागां श्रुतकुसुमैतस्तुन्द्रश्चन्द्रमौलिः नेत्रैर्तस्भिर्वामनकृतणो वीरपुरात्नासः हस्ताग्रगुप्तपाशाङ्कुशरथवरदो नागवक्त्रो ह्यभूषो देवः पद्मासनो भवतु नतसुरो भूतजय विघ्नराजः लं पृथिव्यात्मने गन्धङ्प्यामि आकाशात्मने पुष्पङ्प्यामि वायुवात्मने धूपङ्प्यामि धमदात्मने नैवेद्यङ्प्यामि सोमात्मने ताम्बूलं समर्पयामि गन्धार्विन्दोपचारि सम्पूज्य सकलाराधनैस्वर्चितमस्तु द्वादशपूजाङ्गरिष्ये ओं सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः द्वादशनामपूजां समर्पयामि ओं वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आग्नेयस्रवदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि ज्योतिःशुक्लश्च देरश्च देवानागं सदनं व्रजः प्रभाकरो महादेवादीपों प्रदर्श्यतां दीपं दर्शयामि नैवेद्यार्थे ओं दत्सवितृवरेण्यमर्गो देवश्रीमहि धियो जो नः प्रचोदयात् अमृती भव सत्यं द्वर्तेन परिषिञ्चामि महागणपतये नमः नैवेद्यार्थे इदं कदलीफलं महानैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतोपस्रमति स्वाहा ओं प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा विधानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा कृपया परिरक्षिता मध्यमध्यमृतवाणीं समर्पयामि समर्पित कदलीफलं महानैवेद्यं विसर्जयामि तृप्तिरस्तु नीराजने विनियोगः नीराजनार्थे पुष्पाक्षतां समर्पयामि सकलाराधनैश्वर्चितमस्तु क्षेत्रस्याधिपतिं प्रार्थयेत् ओं क्षेत्रस्य पतिना विजगं हितेने विजामसि रामश्वं पोषजित्वा सरोपणादीर्षे क्षेत्रपालाय नमः वास्तोष्पदे प्रतिजानीहि स्मान् स्वामेशो नमीवो भवानः यत्त्वेमहे प्रतिदन्नोजुरस्वशन्न एतद्युपदेशन्दसपने अमीवहावास्तोष्पदे विश्वारूपाण्या विशन् सखा सुषेव एदिनः गणपतिक्षेत्रपालवास्तोष्पतिभ्यां नमः प्रार्थयामि नमस्करोमि सुमुखश्चैकरन्दश्च कपिलो गजकर्णकः लम्बोदरश्चविकटो विघ्नराजो गणाधिपः धूम्रके दुर्गणाध्यक्षः फालचन्द्रो गजाननः द्वादशैतानि नामानि पठेर्यार्वै विद्यारम्भे विवाहे प्रवेशे गमेरथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्यराजते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनौ ध्यायेत् सर्वविघ्नोपशान्तरे ओं स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे नम्भोदीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहरणकवर्षे बौद्धावतारे अस्मिन् वर्तमाने व्यावहारिके प्रभवादिषष्टिसंवत्सराणां मध्ये क्रोधिना ब्रह्मत्सरस्य उत्तरायणे ग्रीष्मऋतौ आषाढमासे शुक्लपक्षेद्य त्रयोदश्यायां तिथौ भार्गवासरयुक्तायां शुभवार शुभयोग शुभकरण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ मम उपात्तदुर्दक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासरजा प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकथा जनित्वा केनापि पुण्यकर्मविशेषण इदानीन्तन मनुष्ये द्विजन्मविशेषं प्राप्तवतोः अद्यदिने सेवाकर्तॄणां कृष्णशर्मणः कृत्तिकानक्षत्रे वृषभराशोजातस्य वेङ्कटरमणशर्मणः आर्द्रानक्षत्रे मिथुनराशोजातस्य उमेशदीनावधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशोजातस्य सर्वेषां साकुटुम्बानां क्षेमस्थैर्यविर्भयाजुनारोग्य ऐश्वर्याभिवृद्ध्यर्थं
सर्वेषाम् आस्तिक भक्तमहाजनानां सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्म प्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुप्तावस्थासु मनोवाक्कायकर्मेन्द्रिय ज्ञानेन्द्रियव्यापारैः काम क्रोध लोभ मोह मात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्या सुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेद धान्यरौप्य पुरस्तेज शूद्रप्रेष्यत्व अन्तहीनसख्य सुतत्यागदार विक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुर भाषण क्षेत्रहरणादि आतताजित्वदोष परिहारार्थं दत्तापहरण प्रेष्यत्व विखारन परवञ्चन परनिन्दन परधन परदारापहरण पांसादि निषिद्धभक्ष निमित्तानां दारहस्थ पंचमहायज्ञादि अकरण निमित्तानां महापातकानां अतिपातकानां उपपातकानां समपातकानां संकलीकरणानां मलिनीकरणानां अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जागृतः सकत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसादसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसादसिद्ध्यर्थं शरीरे वर्तमान वर्तिष्यमाण समस्त रोगपीठपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थं कुलदेवता इष्टदेवता कुलदेवता प्रसादसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशय फलसिद्ध्यर्थं परयः कृतक्रियमाण करिष्यमाण सकल मंत्र तंत्र यंत्रौषध विषचूर्ण प्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवनवजनित तापत्रय निवृत्त्यर्थं गृहे वसतां द्विपदां चतुष्पदां च नीरोग्य शतायुष्यसिद्ध्यर्थं पुत्रपौत्र धनधान्यतेजो लक्ष्म्यादि सकल संपत् समृद्ध्यर्थं श्री बसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं क्षेत्रे संकल्पित जीर्णोद्धार कार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्री परमेश्वर प्रीत्यर्थं श्री बसवेश्वरस्य पूर्ण अनुग्रह प्रसादसिद्ध्यर्थं अतिरुद्र महायागमः प्रायश्चित्त मंगल शिवाराधनम् आचार्य मुखेन कारयिष्ये। तदंगत्वेन महासंकल्पं महागणपति प्रार्थनं करिष्ये। ओम भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओं नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराजीकरन्ताय विघ्ननाशने शिवसुताय श्रीवरदमूर्तये नमः। ओं शान्ति शान्ति शान्तिः। ओं नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्कुञ्जराय पृथीवते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ति जगतां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूतायाहन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तते वारिवस्त्रायूषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दजते वृत्तीनां पतये नमो नमः स्तवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे श्रीनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्ताजूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सकामिभ्यो जिघागुंसद्भ्यो मुक्तदां पतये नमो नमो शिवद्भ्यो नक्तञ्जरद्भ्यः प्रगन्तानां पतये नमो नमः उष्णीषणे किरिचराय कुलञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च जातेभ्यश्च वो नमो नमः सुमद्भ्यो
जाग्रद्भ्यश्च वो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः सभाभ्यः सभापतिभ्यश्च वो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमः उगणाभ्यस्त्रिगुंहरेभ्यश्च वो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्याक्षुल्लकेभ्यश्च वो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमः सेनाभ्यः सेनानिभ्यश्च वो नमः क्षत्रभ्यः संग्रहेतृभ्यश्च वो नमः सख्यभ्यो रथकारेभ्यश्च वो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः पुण्यश्चेभ्यो इषादेभ्यश्च वो नमः इषकृभ्यो धन्वकृभ्यश्च वो नमो मृगजुभ्यश्च निभ्यश्च वो नमः स्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च क्षितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिवविष्टाय च नमो मीढुस्तमाय च सुपते च नमो ह्रस्वाय च स्वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवे चाचिराय च नमः शीघ्रिजाय च शेभ्याय च नमः ऊर्व्याय च वस्तुल्याय च नमः स्रोतस्याय च दीप्त्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च सुरथाय च नमः शूराय च अवभिन्दते च नमो वर्मिणे च वरूपिणे च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हन्याय च नमो धृष्णवे च प्रवर्षाय च नमो धूताय च प्रहिताय च नमो इषङ्गिणे च श्रुतिमते च नमः तीक्ष्णे च वेदायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्षाय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः एध्रजाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च नमः शम्भवे च मजोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कोल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च नाद्याय च नमः शिष्याय च धेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इरिन्द्याय च प्रपथ्याय च नमः शिगंशिलाय च क्षीणाय च नमः कवर्द्रे च पुलस्तजे च नमो गोष्ठ्याय च गह्याय च नमः स्तल्प्याय च गेह्याय च नमः साक्ष्याय च गह्वरेष्ठाय च नमो हृदयाय च वेष्ठ्याय च नमः पागुंभ्याय च रदस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सोर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपकुरमाटाय चाभिक्षते च नमः आक्षिरते च प्रक्षिरते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो क्षीणकेभ्यो नमो विजिन्मत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ॐ शान्तिः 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 ॐ सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशोजे रुद्राधिभूम्यां तेषाकुं सहस्रजोजने वसन्वादिन्वसि ॐ भूर्भुवस्वरों साम्ब सदाशिवरुद्राय नमः आवाहयामि आवाहित साम्ब सदाशिवरुद्राय नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादार्नजोः पाद्यं पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयमाचमनीयं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यां ददे नमः यात इषुः शिवतमा शिवं बभूवते धनुः शिवा शरव्या जातवतजानो रुद्रमणया याते रुद्रशिवा तनूरघोरा पापकाशनी
सजानस्तनुभाषन्तमजागरिषन्ताभिचाकषैः यामिषं गिरिशन्तहस्ते विवर्षस्तवे शिवाङ्गिरित्रदां कुरु बाहि पुंसेः पुरुषं जगत् शिवेन वदसा त्वा गिरिशाख्या वदामसि यथा नः सर्वमिज्जगदजक्ष्मकं सुमनासत् अध्यबोधदधिभक्ता प्रथमो दैव्योऽभिषक् अहेयश्च सर्वा अञ्जं भजन् सर्वाश्च जातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः मङ्गलः एते वागुं रुद्रा अभितो दिक्षुषिताः सहस्रशो वैशाखं भेड ईमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुतहार्यः उतैनं विश्वाभूतानि सदृष्टो वृणजातिनः नमो अस्तु नीलग्रीवाय सहस्राख्याय पीठुषे अथो ये अस्य सत्तारोहन्तेभ्यो करन्नवः प्रमुञ्चधन्वनस्त्वभजोरार्त्मजोर्जाम् याश्च ते हस्त इषवः पदाता भगवोपप अवतत्यधनुस्त्वकं सहस्राक्षसते सुधे निशीर्य शल्यानां मुखा शिवोरस्सुमरा भव विद्यन् धनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतृम्मेषुष्टमहस्ते बभूव ते धनुः तजास्मान् विश्वतस्त्वमजक्ष्मजा परिभुजा नमस्ते अस्तायुधा जानातदाय धृष्टवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्दने परिते धन्दनो हेतिरस्मान् मृणक्व विश्वतः अथो ज इषुधिस्तवारे अस्मन्निधे हितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्दे दिशाञ्च पतते नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतते नमो नमः सुस्पिञ्जराय ऋषीपते पथीनां पतते नमो नमो बभ्रषाय विद्याधिनेन्नादां पतते नमो नमो हरिकेशायोपपीतिने पुष्टानां पतते नमो नमो भवस्य हेत्यैदगतां पतते नमो नमो रुद्राय तदाविने क्षेत्राणां पतते नमो नमः सूताय हन्त्याय वनानां पतते नमो नमो रोहिताय स्थपतये वृक्षाणां पतते नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतते नमो नमो भुवन्तते वारिवस्त्राय औषधीनां पतते नमो नमः उच्चैर्घोषाय क्रन्दजते पत्नीनां पतते नमो नमः स्नवीताय धावते सत्त्वनां पतते नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतते नमो नमः ककुभाय निषङ्गिणे स्नेनानां पतते नमो नमो निषङ्गिण ईशुधिमते तस्कराणां पतते नमो नमो वञ्चते परिवञ्चते स्तायोनां पतते नमो नमो निचेतवे परिचरायारण्यानां पतते नमो नमः श्रिकाविभ्यो जिघाकुंसद्भ्यो मुष्णदां पतते नमो नमो शिवद्भ्यो नक्तञ्जरद्भ्यः प्रगन्तानां पतते नमो नमः उष्णीषणे गिरिचराय कुलुञ्चानां पतते नमो नमः इषुमद्भ्यो तन्वाविभ्यश्च वो नमो नमः आतन्वादेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आजत्सद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च जानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्योऽष्टपतिभ्यश्च वो नमः नम आव्याधिनेभ्यो विद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रगुंहतेभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषकृभ्यो दन्नकृभ्यश्च वो नमो नमो मृगजुभ्यस्वनिभ्यश्च वो नमो नमः वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्पकेशाय च नमः सहस्राख्याय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो वीभुष्टमाय च समने च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीजसे च नमो वृद्धाय च संवृद्धने च नमो
अग्रजाय च प्रथमाय च नम आशवे चातिराय च नमः शीघ्रिजाय च शीभ्याय च नम ऊर्जाय च तस्संजाय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परदाय च नमो मध्यमाय च अपगद्धाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च सुरथाय च नमः शूराय चावभिन्दते च नमो वन्मिने च वरोधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रवर्षाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे ते श्रुतिमते च नमस्तीक्ष्णे च वेतायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नम एध्रजाय च सत्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नम उग्राय च धीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय च नमः शम्भवे च मजो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय उत्तरणाय च नम आतार्याय च नाद्याय च नमः शस्याय च भेन्याय च नमः श्रीगत्याय च प्रवाह्याय च नम इरण्याय च प्रपथ्याय च नमः किगंशिलाय च क्षदनाय च नमः कवर्धिने च पुलस्तजे च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ठ्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च हरत्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च वर्णसज्ञाय च नमो बगुडमाडाय चाभिघ्नते च नमः आखिलते च प्रक्षिदते च नमो वह्किरिकेभ्यो देवानागुंसजेभ्यो नमो क्षीणकेभ्यो नमो विजन्मत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पदे दरिद्रं नीललोहिता येषां पुरुषाणाम् येषां पशूनां वाभेर्वारोपो येषां किञ्चनावत् याते रुद्रशिवा तनो शिवा विश्वाह भेषति शिवा रुद्रश्च भेषति तदा लोमणजीवसे इमागुं रुद्राय तपसे कपर्तने क्षतद्वीराय प्रभरावहे मतिं यथा नश्चमसद्विपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननातुरम् मृणानो रुद्रोतनो वयस्कृते क्षतद्वीराय नमसा विधेमते यच्छन्दजोष्टमरुराजते पिता तदश्यामदवरुद्रप्रणीतौ मानो वहान्तपुतमानो अर्भकं मान उक्षन्तपुतमान उक्षितं मानो वधेः पितरं मोतमातरं प्रजामानस्तनुवो रुद्ररीरिषः मानस्तोकेतन जयमान आयुषि मानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभावितो वधेर्ह विष्पन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षरद्वीराय सन्तमस्मेते अस्तु रक्षा च नो अधिजदेव प्रोह्यथा च नः शर्म यच्छद्विवरः आह सुहि श्रुतङ्गर्तसंयुवादं मृगन्नभीममुपहत्तुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निभवन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तुपरित्वेषस्य दुर्मतिरघायोः अवस्थिता भगवद्भ्यस्तनुष्वमीड्यस्तोकायतनयाय विडया मीषुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन् विधाय कृत्यं वसान आचरपिनाकं बिभ्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतजोऽन्यमस्मन्निव पन्दुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशारो भगवः पराजीरामुखाकृति सहस्राणि सहस्रशोजे रुद्राधिभूम्यां तेषागुं सहस्रजोजने वधन्वाजन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवाधि नीलग्रीवाश्रिदिगन्धा सर्वा अधः क्षमातराः नीलग्रीवाश्रिदिगन्धादिपकं रुद्रा उपश्रिताः ये वृक्षेषु सत्पञ्चता नीलग्रीवा विलोहिताः ये भूतानामधिपतजो विशिखासः कवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु भूतोजनान् ये पथाम्बतिरक्षत ऐलभृतायुव्युतः ये तीर्थानि प्रचलन्ति शिखावन्तो ऋषङ्गिणः
एतावन्तश्च भूजागुंसश्च दिशो रुद्रावितस्थिरे तेषां सहस्रयोजने वसन्त्वाजिन्मसि नमो रुद्रेभ्यो जय पृथिव्याञ्जे अन्तरिक्षे जय दिविजयेषामन्नं वातो वर्षविषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेजं विष्णोजश्च नोद्वेष्टितं भोजं दधामि त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीशवामृतात् यो रुद्रो अग्नव्यो अप्सुजो ओषधीषुजो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु स्वमुष्टुषयस्वशुश्रुधम् आजो विश्वस्य क्षजतिभेषदस्य यक्ष्वामहेसौ ऊमरसाय रुद्रं नमो देववसुरन्दवस्य अयं मे हस्तो भगवान् अयं मे भगवत्रः अयं मे विष्णुः एष योजकं शिवाविवरसनः एते सहस्रभुजतं पाशामृत्यो भृत्याय हन्तवे तान् यज्ञस्य वाजजा सर्वान् वजामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय मृत्यवे मृत्युवे पाहि सदाशिवो हर नमः पार्वतीपतये हर हर महादेव ॐ शान्तिः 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 महाभिषेक स्नानं समर्पयामि ॐ इमं वस्त्राणि वेवसावसाथेजवोर्च्छिद्रामन्तवोसर्गाः अवातिरथमृतान् विश्वा रतेन मित्रावरुणाथेथे वस्त्रयुग्मं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यच्छारं पुरस्तात् आयुष्यवक्रं मृतमञ्जुषुप्तं यज्ञोपवीतं परमस्वेदः यज्ञोपवीतार्थे पुष्पाक्षतामनुप्यामि श्रीखण्डं चन्द्रं दिव्यं गन्धाढ्यं समरोहरं मनोहरं विलेपनं सुरश्रेष्ठाधारजाज्ञानपारक गन्धद्वारान्दुरातशान्तिपुष्टाङ्गृहिणीम् ईश्वरीं सर्वभूतानान्तामिहोप्येष्यं गन्धान्धारजामि अर्चत प्रार्चित प्रजमेधासोऽर्चिता अर्चन्दपुत्रगा उदवर्णधृष्णर्चिता अक्षतां समर्पयामि आजनेते परायणौर्वारोहन्तु पुष्पणेः तदाश्च पुण्डरीकाणि रुद्रस्य ग्रहा इमे पुष्पाणि च समर्पयामि ॐ नामपूजां करिष्ये ॐ बाबाजी नमः ज्येष्ठाजी नमः रौद्री नमः काल्नी नमः कलविकलन्नी नमः बलविकलन्नी नमः बलप्रमथिन्नी नमः मनोन्मन्ये नमः नवशक्तिपूजां समर्पयामि ॐ नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः स्वर्णपीठं कृपयामि स्वात्मसमस्तपदं शुद्धं त्वामद्य परमेश्वर अरण्याविवहव्यासं मूर्त्यामावाहयाम्यहम् ॐ भूर्भुवस्वरों सशक्तिसाङ्गसायुधसवाहन सपरिवार सर्वालङ्कार भूषितश्री साम्ब सदाशिवरुद्रारों भूर्भुवस्वरों आवाहयामि आवाहितो भव संस्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवगुण्ठितो भव मृतीकरणो भव व्याप्तो भव प्रसन्नवरदो भव क्षमस्वासान्निध्यं गुरु ॐ तत्पुरुषादिद्महे महादेवादिधीमहि तन्नो रुद्रः प्रचोदयात् इदमर्घ्यमिदमर्घ्यं वामदेवऋषिः पङ्क्तिश्छन्दः सदाशिवरुद्रो देवता बिभ्रद्दोर्भ्यः कुठारं मृगमभजपरो सुप्रसन्नो महेशः नानालङ्कारदीप्तं सरसिदनिरजो व्याघ्रतन्मात्तवासाः ध्येयो मुक्तापरागामृतसकलिता त्रिप्रभः पञ्चवक्त्रः रक्षः कोटिरकोटिघटिततुहिनरोच्चष्कलोत्तुङ्गमौलिः ॐ लं पृथिव्यात्मनेर्मा गन्धं ज्ञापयामि आकाशात्मनेर्मा पुष्पं ज्ञापयामि यं वायुवात्मनेर्मा धूपं ज्ञापयामि क्षममृतात्मनेर्मा नैवेद्यं ज्ञापयामि संसोमात्मनेर्मा ताम्बूलं समर्पयामि गन्धादिपञ्चोपचारी सम्पूज्य सकलाराधनैश्वर्तितमस्तु द्वादशनामपूजां करिष्ये ॐ महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्गनासनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशनामपूजां समर्पयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् महागणाधीश्वराय नमः साम्बसदाशिवोत्तमे नमः धूपमाघ्रापयामि धूरसि धूर्वन्तन्धोर्भजं भजन्धोर्वापः धूपमाघ्रापयामि साध्यं त्रिवत्युक्तमन्यथा ज्योतिषं दीपं ग्रहाण देवेश त्रैलोक्यतिमिरावः दीपं दर्शयामि नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दस्सविता देवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहि धियो यो नः प्रचोदयात् ठन्नमृते भव सत्यं कर्तेन परिषञ्चामि साम्ब सदाशिवमूर्तये नमः महागणाधीश्वराय नमः नैवेद्यार्थेनं नालिकेरखण्डं च कदलीफलं नमः नैवेद्यं निवेदयामि तत्सर्वमस्तु अमृतोपस्त्रमसि स्वाहा ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा
ओम ब्रह्मणे स्वाहा कृपया परिरक्षिता मध्ये मध्ये अमृतपानीयं समर्पयामि समर्पित नालिकेरखण्डं च कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु अधिकपुण्यफलप्राप्त्यर्थे मङ्गलनीराजने विनियोगः ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वपां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविघ्नाय नमो बलविघ्नाय नमो बलाय नमो बलप्रधानाय नमः सर्वभूतगणाय नमो हरोन्मदाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तुभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो संवत्सरमेवावरुन्धे औन्दीभूति उद्वैङ्गाः ऊर्ध्वमेवावरुन्धे चित्रनक्षत्रं भवति चित्रं वा चित्रं वा यदश्वमेधस्मृद्धै हिरण्यपात्रं महो पूर्णं दधाति मधव्यो सानीति एकधा ब्रह्मण उपहरति एकधैव यजमान आजुस्तेजो दधाति संवसदाशमूर्तये महागणाधीश्वरार्वः वेदोक्तकर्पूरमङ्गलनीराजदीपं दर्शयामि रक्षान्धारयामि ओम गणानान्त्वा गणपतिगुं भवामहे कविं कवीनामुपमश्रवस्तवम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनः शृण्वन्नोतिभिः सीदसादनं श्रीविघ्नेश्वराय नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः राजाधिराजाय प्रसह्य साहिने नमो भजं वै श्रवणाय कुर्महे समे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः पर्याप्त्या अनन्तराजाय सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रगतिलीनस्य यः परः स महेश्वरः संवसदाशमूर्तये नमः महागणाधीश्वराय नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि धर्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापात्मा पापसम्भवः राहि मां कृपया देवशरणागतवत्सल प्रदक्षिणनमस्कारादि सर्वोपचारपूजाः समर्पयामि पश्चात् प्रसन्नपूजां करिष्ये ओम महादेवाय नमः महेश्वराय नमः शंकराय नमः वृषभध्वजाय नमः कृत्तिवासते नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालन्द्राय नमः गजाननाय नमः महागणपते नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि यस्य स्मृत्यादनामोक्त्या पूजायज्ञक्रियादिषु न्यूनं सम्पूर्णतां याति सद्यों देतमच्युताम् इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनसा वाचा कर्मणास्ताभ्यां पद्भ्यामुदरेण हृष्णाय स्मृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु कायेन वाचा मनसेन्द्रियैर्वाध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवायेति समर्पयामि अनेन मंगल शिवाराधनकर्मणा श्रीपरमेश्वरः प्रीयताम् तत्सद्ब्रह्मार्पणमस्तु स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम्
आयुष्यं वेदमारोग्यं देहि मे परमेश्वर ॐ इडादेवहोर्मनुर्यज्जनेर्बृहस्पतिरुक्था मदानिषगं सृषद्विश्वे देवाः सूक्तमाचः पृथिवीमातर्वामाहिकं सैर्मधुमनिश्चे मधुजनिश्चे मधुभक्ष्यामि मधुमदिष्यामि मधुमतीन् देवेभ्यो वाचबुद्ध्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोनुपदन्तु ॐ शान्तिः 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 हरिः ॐ